श्रीगुरुभ्यो नमः। हरिः ओं। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं लब्धनानागमस्थित्यै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 3 अध्यायं 15 युधाचित् वीरसेन युद्धम्। ओं नमः चण्डिकायै। व्यासोवाच संयुगे सति तत्र भूपयो राघवाय समुपातशस्त्रयोः क्रोधलोभवशयोः समं ततः सम्बभूव तुमुलस्तु विमर्तः संस्थितः समरे धृतचापः पार्थिव प्रतुलबाहुयुधाजित् संयुत स्वबलवाहनादिकैः आहवाय कृतनिश्चयो नृपः वीरसेनैः सैन्य संयुत छात्रधर्ममनुसृत्य संगरे पुत्रिकात्मजहिताय पार्थिवः संस्थितः सुरपते समतेजाः। स बाणवृष्टिं विससर्ज पार्थिवो युधाजितं वीक्ष्य रणे स्थितं च गिरिं तटित्वा निवतोय वृष्टिभिः क्रोधान्वितः सत्यपराक्रमोऽसौ तं वीरसेनोऽभिषिकैर्शिलाजितैः समावृणोदाशु कमैरज्जिह्मगैः चिच्छेदपाणैश्च शिलीमुखासौ तेनैव मुक्ता नतिवेगपातिनः गज्जरततुरगाणां सम्बभूवाति युद्धं सुरनरमुनिसङ्गैः वीक्षितं चातिकोरं विततविहगवृन्दैरावृतं व्योम सद्यः पिशीतमशितुकामैः काकगृध्रातिपिच्च तद्राद्भूत क्षतज सिन्धुर् कीर्णानि भिन्नपुलिने नरमस्तकानि केशावृतानि च विभान्ति यथैव सिन्धौ तुम्बीफलानि विहितानि विहर्तु कामैः बालैर्यथार्विसुता प्रभवैश्च नूनं वीरमृतं भुवि गतं पतितं रदाद्वै गृध्रफलार्थमुपरि प्रमदीति मन्ये जीवोऽप्यसौ निजशरीरमवेक्ष कान्तं काङ्क्षद्यहोति विवशोऽपि पुनः प्रवेष्टम् आजौ हतोऽपि निर्वरसु विमानरूढः स्वाङ्गे स्थितां सुरपदं प्रवदत्यपीठं पश्यादुना मम शरीरमिदं पृथिव्यां बाणाहतं निपतितं करबोरुकान्तम् एको हतस्तु रिपुणैव युद्धे मृतौ च सुपटौ दिवि संगतौ तावन्योन्शस्त्रनिगतौ सह संप्रयादौ तत्रैव जग्नतु रत्नं परमाहितास्त्रा वेगाप्सरोऽर्थविगतौ कलहाकुलौ च कच्चिद् युवा समाधिगम्य सुराङ्गनां वै रूपादिकां गुणवतीं किल भक्तियुक्तः स्वीयान् गुणान् प्रविदतान् प्रवदंस्तदासौ तां प्रेमदामनुचकार च योगयुक्तः भौमं रजोतिविततं दिवि संस्थितं च रात्रिं चकार धरणिं च समावृणोद्यत् मग्नं तदेव रुधिराम्बुनितावत् कस्मात् भ्रातुर्बभूव रविरप्यति कान्तियुक्तः कच्चित् कत संग्रामे संवृते तत्र युजातित् पृथ्वीपतिः जगान वीरसेनं तं बाणैस्तीव्रैः सुदारुणैः निगतः स पपातोर्व्यां छिन्नमूर्धा महीपतिः प्रभग्नं तत्फलं सर्वं निर्गतं च चतुर्दिशं मनोरमा हतं श्रुत्वा पितरं रणमूर्धने पयत्रस्तात सञ्जाता पितुर्वैरमनुस्मरन् हनिष्यति ज्योतित्वै पुत्रं मम दुराशयः राज्यलोभेन पापात्मा चेति चिंता परा भवत् किं करोमि क्व गच्छामि पिता मे निगतोरणे भर्ता चापि मृतोऽद्यैव पुत्रोऽयं मम बालकः कुलोपोऽधीव च पापिष्टः तेन को न वशीकृतः पितरं मातरं भ्रातॄन्
गुरून् स्वजनबान्धवान् हि हन्दिलोपसमाविष्टो जनो नात्र विचारणा अपक्षपक्षणं लोपादगम्यागमनं तथा करोति किल दृष्टोऽर्थधर्मत्यागं तथा पुनः न सहायोऽस्ति मे कच्चिन्नगरेऽत्र महाबलः यदा दारे स्थिता चाहं पालयामि सुतं शुभं हते पुत्रे नृपणेनाद्य किं करिष्याम्यहं पुनः न मे त्रेतास्ति भुवने येन वै सुस्थिता ह्यहं सापि वैरयुता कामं सपत्नी सर्वदा भवेत् लीलावती न मे पुत्रो भविष्यति दयावती युधाजिति समायाते न मे श्रूयते हि पुरन्द्रेण मातुर्गर्भगतः शुशुः कृन्तितः सप्तदा पश्चात् कृतास्ते सप्तदा प्रविश्य चोदरं मातुः करे कृत्वाल्पकं भविं एकोनपञ्चाशदपि ते भवन्मरुतो दिवि सपत्न्यैकरत्नं तत्तं सपत्न्या नृपभार्यया गर्भनाशार्थमुद्दिश्य पुरैदत्वै मया श्रुतं जातस्तु बालकपश्चादेहे विषयुतः किल तेनासौ सागरो नाम विख्यातो भुविमण्डले जीवमानोत भर्ता वै कैकेय्या नृपभार्यया रामप्रव्राजितो ज्येष्ठो मृतो दशरथो नृपः मन्त्री न मे भ्राता तथा शूरो यो मां बन्धात् प्रमोचयेत् महत्कष्टं च सम्प्राप्तं मया वै दैवयो गतः उद्यमः सर्वथा कार्यः सिद्धिर्दैवाति जायते उपायं पुत्ररक्षार्थं करोम्यद्यत्वरान्विता इति सञ्चिन्त्य सा बाला विदल्लं चातिमानिनं निपुणं सर्वकार्येषु चिन्त्यं मन्त्रिवरोत्तमं समाहूय तमेकान्ते प्रोवाच बहुदुःखिताः गृहीत्वा बालकं हस्ते रुदती दीनमानसा पिता मे निहतः संख्ये पुत्रोऽयं बालकस्तथा युधाचित् बलवान् राजा किं विधेयं वदस्व मे तामुवाच विदल्लोऽसौ नात्र स्थातव्यमेव च तत्र मे मातुलः श्रीमान् वर्तते बलवत्तरः शुभाहुरीति विख्यातो रक्षिता स भविष्यति युधाचित् दर्शनोत्कण्ठ मनसा नगरात् बहिः निर्गत्य रथमारुह्य गन्तव्यं नात्र संशयः इत्युक्ता तेन सा राज्ञी गत्वा लीलावतीं प्रति उवाच पितरं दृष्टं गच्छाम्यद्य सुलोचने इत्युक्त्वा रथमारुह्य सैरन्ध्री संयुता तदा विदल्लेन च संयुक्ता निःसृता नगरात् बहिः त्रस्ता ह्यार्तादिकृपणा पितुशोकसमाकुला दृष्ट्वा युधाजितं भूपं पितरं गतजीवितं संस्कार्य च त्वरा युक्ता वेपमाना पयाकुला दिनद्वयेन सम्प्राप्ता निषादैर्लुण्ठिता तत्र गृहीतं सकलं वसुरथं चापि गृहीत्वा ते निर्गता दस्य वशटाः रुदती स्वतमादाय चारुवस्त्रा मनोरमा निर्ययो जाह्नवीतीरे सैरन्ध्रीकरलम्बिता आरुह्य च भया शीघ्रं मुटूपं सा पयाकुला तीर्त्वा भागीरथीं पुण्यां ययौ त्रिकूटपर्वतं भारद्वाजाश्रमं प्राप्ता त्वरया च भयाकुला संवीक्ष्य तापसांस्तत्र संजाता निर्भयत्तदा मुनिना सा ततः पृष्टा काशीकस्य परिग्रहः कष्टेनात्र कथं प्राप्ता सत्यं ब्रूहि शुचिस्मिते देवी वा मानुषी वासि बालपुत्रा वने गतम् एवं सा मुनिना पृष्टा नोवाच वरवर्णिने रुदति दुःखसन्तप्ता विदल्लं च समादिशत् विदल्लसत्तमुवाचेदं ध्रुवसन्धिर्नृपोत्तमः तस्य भार्या धर्मपत्नी नाम्ना चेयं मनोरमा सिंहेन निहतो राजा सूर्यवंशी महाबलः पुत्रोऽयं नृपतेस्तस्य नाम्ना चैव सुदर्शनः अस्या पिताति धर्मात्मा दौहित्रार्थं मृतोरणे युधाचित् पयसन्त्रस्ता सम्प्राप्ता विजने वने त्वामेव शरणं प्राप्ता बालपुत्र नृपात्मजा त्राता भव महाभाग त्वमस्य मुनिसत्तम आर्तस्य रक्षणे पुण्यं यज्ञातिकमुदाहृतं पयत्रस्तस्य दीनस्य विशेषफलदम्
पुत्रं पालय सुवृते न ते भयं विशालाक्षि कर्तव्यं शत्रुसम्भवं पालयस्व सुतं कान्तं राजोतेयं भविष्यति नात्र दुःखं कथाशोकः कदाचित् सम्भविष्यति व्यासोवाच इत्युक्ता मुनिना राज्ञी स्वत्ता सा सम्बभूवः उटजे मुनिना दत्ते वीतशोका तदा वसत् सैरन्ध्रीसहिता तत्र विदल्लेन च संयुता सुदर्शनं पालयानान्यवसत् सा मनोरमा इति श्रीमद्देवी भागवत महापुराणे अष्टादशसाहस्र्यां संहितायां तृतीयस्कन्धे मनोरमया भारद्वाजाश्रमं प्रति गमनं नाम पञ्चदशोऽध्यायः। ओम श्री जगदम्बार्पणमस्तु।